रुद्रेशस्य नमस्कारः। रामनगरग्रामे गङ्गाधरः ग्रामाधिकारी आसीत्। तस्मिन् अहङ्कारः अधिकः आसीत्। कदाचित् सः कर्मकरं वीरभद्रम् उक्तवान्, यदा यदा अहं बहिः गमिष्यामि तदा तदा भवान् अपि मया सह आगच्छतु। कोऽपि मां न अभिजानाति चेत् भवान् तस्य पुरतः मम परिचयं वदतु इति। तदा श्रुत्वा वीरभद्रः पृष्टवान्, भवन्तं केन अभिजानन्ति इति मया कथं ज्ञातव्यम् इति। अहं यदा ग्रामे अटन् भवामि तदा यः मां नमस्करोति सः मां जानाति इत्यर्थः। यः मां न नमस्करोति सः मां न जानाति इति भवान् चिन्तयतु इति उक्तवान् गङ्गाधरः। एतस्मात् गङ्गाधरस्य स्वभावं ज्ञातवान् वीरभद्रः। अतः यदा गङ्गाधरः बहिः गच्छति स्म तदा एतस्मिन् विषये जागरूकतया व्यवहरति स्म सः। केचन जनाः गङ्गाधरं दृष्ट्वा अनुक्षणम् एव नमस्कुर्वन्ति स्म। अपरिचिताः यदा प्राप्यन्ते तदा वीरभद्रः एषः ग्रामाधिकारी इति गङ्गाधरस्य परिचयं कारयति स्म। तदा ते तं नमस्कुर्वन्ति स्म। कदाचित् परिचितः अपि विस्मरति चेत् वीरभद्रः ग्रामाधिकारिणः पृष्ठतः स्थित्वा नमस्करोतु इति अभिनयेन दर्शयति स्म। रुद्रेशः नाम कश्चित् तद्ग्रामे आसीत्। सः स्वाभिमानी गर्वितः च अस्ति इति केचन वदन्ति स्म। कदाचित् तस्य पुरतः एव गङ्गाधरः वीरभद्रः च गच्छन्तौ आस्ताम्। तथापि रुद्रेशः गङ्गाधरस्य नमस्कारम् अकृत्वा अग्रे गतवान्। सः कः? मां सः न दृष्टवान् वा? मम परिचयः तस्य नास्ति वा इति गङ्गाधरः कोपेन वीरभद्रं पृष्टवान्। रुद्रेशस्य स्वभावं ज्ञातवान् वीरभद्रः। भवतः परिचयः तस्य अस्ति एव, सः भवन्तं न दृष्टवान् स्यात् इति गङ्गाधरम् उक्तवान्। वीरभद्रस्य वचनात् गङ्गाधरस्य तृप्तिः न जाता। गच्छतु, एतस्मिन् विषये निर्णयः भवेत् एव। सः यावत् मां न नमस्करोति तावत् गृहं न गच्छेयमहम् इति वदन् गङ्गाधरः ततः प्रतिनिवृत्तवान्। उभौ अपि रुद्रेशम् अनुसृत्य किञ्चित् दूरं गतवन्तौ। रुद्रेशः कस्यचित् आपणस्य पुरतः स्थित्वा कदलीफलं क्रीणन् आसीत्। गङ्गाधरः वीरभद्रः च तेन मार्गेण एव गत्वा तस्य आपणस्य पुरतः एव स्थितवन्तौ। रुद्रेशः तौ उभौ अपि आपादमस्तकं दृष्ट्वा स्वकार्ये मग्नः अभवत्। तदा गङ्गाधरः वीरभद्रं शनैः उक्तवान्, वीरभद्र, सः मां दृष्टवान् परन्तु नमस्कारं न कृतवान् इति। प्रायः सः न जानाति यत् भवान् कः इति। सुसमयं दृष्ट्वा भवतः परिचयं कारयामि अहम् इति वीरभद्रः उक्तवान्। पुरतः एव सः जनः अस्ति चेदपि भवान् वदति खलु सुसमयं दृष्ट्वा परिचयं कारयामि इति। इदानीम् एव तत् कार्यं करोतु भोः इति वीरभद्रं सूचितवान् गङ्गाधरः। अनन्तरं वीरभद्रः रुद्रेशेन सह सम्भाषणं कृत्वा गङ्गाधरस्य परिचयं कारितवान्। तत् श्रुत्वा रुद्रेशः, एवं वा, ग्रामाधिकारी नूतनः इति वार्ता श्रुता आसीत् मया। एषः एव वा सः? द्रष्टुं तु सम्यक् अस्ति इति वीरभद्रं वदन्, स्वामिन्, सौन्दर्येण किमपि प्रयोजनं नास्ति। अस्वास्थ्यकारणतः पूर्वतनग्रामाधिकारी रामनगरतः गतवान् अस्ति, परन्तु तस्मिन् ग्रामजनानां सर्वेषाम् अतीव प्रीतिः आसीत्। भवान् अपि तादृशः उत्तमः भवतु इति गङ्गाधरम् उक्तवान्। रुद्रेशः नमस्कारम् अकृत्वा उपदेशं कृतवान् इति कारणतः गङ्गाधरः नितरां कुपितः अभवत्। सः वीरभद्रं जागरयन्
तं चुटितवान्। अनुक्षणम् एव वीरभद्रः, स्वामिन्, भवान् ग्रामाधिकारिणम् इदं प्रथमतया पश्यन् अस्ति, तं नमस्करोतु तावत् इति रुद्रेशम् उक्तवान्। अहो, एवं करणीयम् इति दर्शनसमनन्तरं मम मनसि न स्फुरितम् एव। अलं गतस्य चिन्तया मम नमस्कारं स्वीकर्तुम् अद्य एतस्य भाग्यं नास्ति इति भावयतु भवान् इति वीरभद्रम् उक्तवान् रुद्रेशः। इदानीम् अहं भवन्तं स्मारितवान् खलु, इदानीं वा नमस्कारं करोतु भवान् इति पुनः उक्तवान् वीरभद्रः। तदा रुद्रेशः कोपेन, यस्य जनस्य दर्शनात् गौरवभावः मयि उत्पद्यते तम् एव अहं नमस्करोमि, न तु अन्यस्य वचनं श्रुत्वा। इदानीं भवतः वचनं श्रुत्वा तं नमस्करोमि चेत् भवतः वचनाय गौरवं दत्तं भवति, न तु तस्मै इति उक्तवान्। भवतः वचनस्य आशयः कः? मां नमस्करोतु इति तेनैव भवान् वक्तव्यः आसीत् वा इति पृष्टवान् वीरभद्रः। वीरभद्रः, शृणोतु तावत्, यः सूचयित्वा नमस्कारं प्राप्नोति तस्मै भिक्षुकः अपि गौरवं न ददाति। एतादृशं ज्ञानं भवतः न स्यात्, परन्तु ग्रामाधिकारिणः तु भवेत् एव इति उक्तवान् रुद्रेशः। एतस्मात् अतीव अपमानितः गङ्गाधरः मौनं स्थितवान् आसीत्। गृहं प्रति गमनस्य अनन्तरं पुनः रुद्रेशस्य विषये गङ्गाधरः यदा कटुवचनानि उक्तवान्, तदा वीरभद्रः मध्ये एव तत् निवार्य, स्वामिन्, तस्य विषये भवान् मा चिन्तयतु। सः रुद्रेशः ज्येष्ठेभ्यः देवेभ्यः च ऋते अन्यान् न नमस्करोति। तस्य विषये हस्तक्षेपः क्रियते चेत् अवमानः एव भवति, न तु किमपि प्रयोजनम् इति सान्त्वनं कृतवान्। अहं ग्रामाधिकारी अस्मि, यः मां न नमस्करोति तेन हानिः अनुभोक्तव्या एव इति कोपेन उक्तवान् गङ्गाधरः। ततः सः एतस्य प्रतीकारं कर्तुं समयं प्रतीक्षमाणः स्थितवान्। अनन्तरं ग्रामाधिकारी रुद्रेशस्य स्वभावविषये सर्वान् विचार्य ज्ञातवान् यत् रुद्रेशः उत्तमः, सः सर्वेषां साहाय्यं कुर्वन् सत्यं नीतिं च अनुसरन् अस्ति, सः कदापि दोषं न करोति इति। कथं रुद्रेशः मम समीपम् आनेतव्यः इति बहुधा विचिन्त्य गङ्गाधरः कश्चित् उपायम् अन्विष्टवान्। अथ कदाचित् रुद्रेशः सुन्दरनामकेन निर्धनकृषिकेण मिलितः। सः रुद्रेशम् उक्तवान्, स्वामिन्, यदा गङ्गाधरः मिलति स्म तदा सर्वदा अहं तं नमस्करोमि स्म। कदाचित् गमनसमये अनवधानेन तम् अहं न नमस्कृतवान्। एतस्मात् सः कुपितः अभवत्। एतावत् पर्यन्तम् अहं करं भागशयः अर्पयामि स्म, परन्तु इदानीं सः वदति यत् सर्वम् अपि युगपत् एव दातव्यम् इति। मया किं करणीयम् इति। तादृशजनान् भवान् किमर्थं नमस्करोति? तेन कः लाभः भवतः? भवता दातव्यं धनम् अहं ग्रामाधिकारिणे दास्यामि। इतः परं भवान् गङ्गाधरं मा नमस्करोतु इति उक्तवान् रुद्रेशः। अधिकारी न नमस्क्रियते चेत् हानिः न भवेत् वा इति पृष्टवान् सुन्दरः। तदा सुन्दरः उक्तवान्, यः प्रतिदिनं नमस्करोति सः कदाचित् न नमस्करोति चेत् अपराधः, यः प्रतिदिनं न नमस्करोति सः कदाचित् नमस्करोति चेत् सन्तोषः भवति। यदा आवश्यकता अस्ति तदा केवलम् अधिकारिणः नमस्करणीयाः, तेन प्रयोजनं सिद्धयति। अन्यथा सर्वः अपि नमस्कारः निष्प्रयोजकः भवेत् इति। सुन्दरः एतां वार्तां यावत् गङ्गाधरं सूचितवान्, ततः पूर्वम् एव रुद्रेशस्य द्वारा केचन ज्ञातवन्तः। अतः तदारभ्य केचन गङ्गाधरस्य नमस्कारं परित्यक्तवन्तः।
केनचित् उपायेन रुद्रेशः भायनीयः इति गङ्गाधरस्य उद्देशः आसीत्, परन्तु तस्य उपायस्य विपरीतः एव परिणामः जातः आसीत्। इदानीं रुद्रेशस्य कारणतः ग्रामे मम गौरवं नश्यति खलु इति गङ्गाधरेण महती चिन्ता प्राप्ता। एवं सति कदाचित् रुद्रेशस्य पौत्रः सर्पेण दष्टः। तदा सः आक्रोशं कुर्वन् पतितवान्। रुद्रेशस्य पुत्रः वैद्यम् आनेतुं गतवान्। एतां वार्तां ज्ञात्वा गङ्गाधरः उक्तवान्, अहं सर्पमन्त्रं जानामि। रुद्रेशः आगत्य मां नमस्करोति चेत् अहं तस्य पौत्रस्य उज्जीवनं कुर्याम् इति। एतत् श्रुत्वा अपि रुद्रेशः गङ्गाधरस्य गृहं न गतवान्। वैद्येन उत्तमम् औषधं दत्तम् इति कारणतः तस्य पौत्रः जीवितवान्। परन्तु रुद्रेशस्य आग्रहस्वभावात् सर्वे जुगुप्सिताः अभवन्। केषाञ्चित् दिनानाम् अनन्तरं रुद्रेशस्य कर्मकरः अपि सर्पेण दष्टः। सः अनुक्षणम् एव, स्वामिन्, येन सर्पेण भवतः पौत्रः दष्टः आसीत् तं सर्पम् अहं मारितवान्। तेन सह यः अपरः सर्पः आसीत् सः द्वेषेण मां दष्टवान् अस्ति। अतः मन्त्रेण एव अहं जीवितुं शक्नोमि। अहं तु सामान्यः कर्मकरः अस्मि। अतः गङ्गाधरः मम समीपम् आगत्य मन्त्रोच्चारणं न कुर्यात्, मम जीवनं समाप्तम् एव इति रोदनं कृतवान्। भवान् चिन्तां मा करोतु, गङ्गाधरम् अहम् आनेष्यामि। तावता वैद्यस्य हस्तात् औषधं स्वीकरोतु इति तस्य सान्त्वनं कृत्वा रुद्रेशः ग्रामाधिकारिणः गङ्गाधरस्य गृहं गतवान्। तत्र गङ्गाधरः वीरभद्रेण सह सम्भाषणं कुर्वन् आसीत्। तदा रुद्रेशः गङ्गाधरं नमस्कृत्य प्रवृत्तं सर्वम् उक्तवान्। भवान् आगत्य मन्त्रोच्चारणं कृत्वा कर्मकरम् उज्जीवयतु। तथा करोति चेत् प्रतिदिनम् आगत्य एवमेव अहं भवन्तं नमस्करिष्यामि इति उक्तवान् च। तस्य वचनं श्रुत्वा गङ्गाधरः दिङ्मूढः जातः। शिरः अवनमय्य सः क्षीणस्वरेण, भवान् मां नमस्करोतु इति उद्देशेन मया तथा उक्तम्। वस्तुतः अहं सर्पमन्त्रं न जानामि एव इति उक्तवान्। तदा रुद्रेशः हसन्, सर्पमन्त्रे मम विश्वासः नास्ति एव। इदानीं सर्पदंशनेन कर्मकरे विषवर्धनं न जातम्, परन्तु सर्पमन्त्रविषये तस्य विश्वासः अस्ति। भवान् यदि मन्त्रोच्चारणं न करोति तर्हि अन्धविश्वासेन एव सः मृतः भवेत्। अतः कृपया भवान् आगत्य मन्त्रोच्चारणं करोतु इति उक्तवान्। अनन्तरं गङ्गाधरः रुद्रेशेन यथा उक्तं तथा एव कृतवान्। कर्मकरः अपि जीवितः। परन्तु ततः आरभ्य यदा रुद्रेशः गङ्गाधरं नमस्करोति स्म तदा गङ्गाधरः तत् निवारयति स्म। स्वयम् एव रुद्रेशं नमस्करोति स्म च। कथा समाप्ता।